ॐ हर्यों वा पवित्रः पवित्रो वा सर्वावस्थागतो विवाजस्मरेत पुण्डरीकाक्षां सा वाहिजाभ्यन्तरसजे। ॐ पुण्डरीकाक्ष पुनात पुण्डरीकाक्ष पुनात पुण्डरीकाक्षः। ॐ हर्यों वायुः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः शमीहसे ततो नो यभयन् कुरु शन्नः कुरु प्रजाभ्यो यभयान्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष शान्तिर्भवतु। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विषवाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णुं भवहरं सर्वलोकैकनाथं। या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मनां कृतधिया हृदयेश बुद्धे श्रद्धा सदं कुलजनं प्रभवस्य लज्जां तां तां तस्म परिपालय विश्वा। हरि ओं तत्पायामि ब्राह्मणा वन्दमानस्तदेः शाश्वते यजमानो हविर्भिः अहेनमानो वरुणेह बोधर्षघोषमान आयुः प्रमोखि। ॐ भूर्भुवस्वः पञ्चाङ्गपीठदेवताभ्यो नमः। वरुणदेवताभ्यो नमः। ध्यानार्थे अक्षरपुष्पाणि समर्पयामि। सब शशि जी के हाथ में दे दीजिए। ॐ हर्यों गणानाद्वा गणपतिगो घवावहे प्रियाणाद्वा प्रियपतिगो घवावहे निधेनाद्वा निधिपतिगो घवावहे वशो ममयाहमजानि गर्भधमात्वमजासि गर्भधाम्बा अम्बे अम्बिके अम्बालिके नवानयति कशना ससतस्वगः सुभद्रिकां कापीलभाषणिं। ॐ श्रेष्ठते लक्ष्मेश्च वन्यामहो रात्रे पार्श्वेन चतराणि रूपम अशभिनो व्याप्तं मयिखणनिखाणमं मयिखाणः सर्वलोकमयिखाणः। ॐ पूर्वस्व इह गच्छ इह तिष्ठः स्वपरिवारः सायुक्तः सयुक्तः। ध्यानं ध्यानार्थे अक्षरपुष्पाणि समर्पयामि। तदनुपरान्ते हाथ जोड़ लेंगे। ॐ विघ्नेश्वराय वरदा यसुरा प्रियाय।